निगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। कथमं सूत्रम् अस्ति? 1834-35 उपाधिभ्यां त्यकन्नासन्नारूढयोः। अस्तु, एतावत् पर्यन्तम् आगतमिति मन्ये। अवात् पुटारच्छ इति अभवत् वा? अभवत्। एतत् सर्वम् अभवत्। निर्बिडच् बिरि सचौ इति अभवत्। इनच् पिडच् गचिच इति सूत्रमपि अभवत्। तदनन्तरम् अग्रे उपाधिभ्यां त्यकन्नासन् आरूढयोः इति अग्रिमं सूत्रम्। उपाधिभ्यां त्यकन्नासन् आरूढयोः। उपाधिभ्यां त्यकन्नासन् आरूढयोः इति तत्र उपाधिभ्यां त्यकन् आसन्नारूढयोः इति पदच्छेदः। तत्र उप तथा अधि इति उपसर्गद्वयं तेभ्यः संज्ञायाम् इति अनुवर्तते। संज्ञायाम् इति अनुवर्तते। संज्ञायाम् इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वं यथा पूर्वं भवति। संज्ञायाम् इति अनुवृत्य किं भवति सूत्रार्थः? उप अधि इति उपसर्गेभ्यः यथाक्रमम् उप इति उपसर्गात् आरूढ इत्यर्थे, अधि इति उपसर्गात् आसन्न इत्यर्थे। पश्यतु अत्र उप अधि आभ्यां यथासंख्यम् आसन्न आरूढयोः वर्तमानाभ्यां स्वार्थे त्यकन् प्रत्ययः स्यात्। उप इत्यस्मात् आसन्नार्थे, अधि इति उपसर्गात् आरूढार्थे च त्यकन् इति प्रत्ययः भवति। त्यकन् इति प्रत्ययः भवति। आसन्नमिति समीपम् इत्यर्थः, आरूढमिति उच्चम् इत्यर्थः। आसन्नशब्दस्य अर्थः समीपम्, आरूढम् इत्यस्य अर्थः उच्चम् इति अर्थः। तत्र एवमस्ति, पर्वतस्य आसन्नं स्थलं, पर्वतस्य प्रान्तप्रदेशः, सानुप्रदेशः, यदा पार्श्वप्रदेशः, तस्य कृते कः शब्दः भवति? उपत्यका इति अस्ति। पर्वतस्य आसन्नं स्थलम् इत्यर्थे उपत्यका इति प्रयोगः। उपत्यका तत्र एवमस्ति, कस्य समीपं कस्य उच्चम् इति आकाङ्क्षायां संज्ञाधिकारात् पर्वतस्य इति लभ्यते। तत्र संज्ञाधिकारः, तेन अयं संज्ञा अस्ति। उपत्यका इति तस्मिन्नेव अर्थे प्रयुज्यते।
अन्यार्थे प्रयुज्यते इति न। उपत्यका इत्युक्ते केवलं पर्वतस्य आसन्नप्रदेशः एव उपत्यका इति संज्ञा अस्ति। कस्य समीपम् इति पर्वतस्य आसन्नम् इति। कस्य उच्चम् इति द्वितीयम् उदाहरणम् आरूढं स्थलम् अथित्यका इति अस्ति। अथित्यका तर्हि उपत्यका अनन्तरम् अथित्यका इति शब्दद्वयम् उभयमपि पर्वतस्य उच्चं स्थानम् इत्यर्थः। पर्वतस्य उच्चम् इत्यर्थे अथित्यका इति प्रयोगः, पर्वतस्य आसन्नं स्थलम् इत्यर्थे उपत्यका इति प्रयोगः। उपत्यप्रदेशः इति वदति, यदा स्लोप् एरिया इति पर्वतस्य अन्तिमः भागः। उपत्यकन् नकारस्य लोपः भवति, उपत्यक उपत्यक इति शब्दः भवति। अथित्यकन् अथित्यक इति शब्दः भवति, स्त्रीलिङ्गशब्दः भवति। उपत्यका अनन्तरम् अथित्यका इति। तर्हि तावदेव अस्ति तस्मिन् विषये। एतत् सर्वम् उपसर्गात् भवति इति कृत्वा बहु सरलमस्ति, तेन प्रत्ययः योजनीयः, तावदेव अस्ति। अनन्तरं किमस्ति? अनन्तरमस्ति कर्मणि घटो अटच् अटच्। कर्मणि घटो अटच् इति सूत्रम्। कर्मणि शब्दः, कर्मणि इति एकः शब्दः, घटः इति अपरः शब्दः, तृतीयः शब्दः अटच्। अटच् इति प्रत्ययः, नवीनः प्रत्ययः। अटच् इति प्रत्ययः, अटच् इति प्रत्ययः। एकैकविशिष्टप्रत्ययाः भवन्ति। अटच् इति कर्मठः इति प्रयोगः। कर्मठः, कर्मणि, तत्र घटः इति शब्दः अस्ति भो। घटः इति मट्का घटः नास्ति, सः घटः नास्ति, घटति इति घटः। तत्र एवम् अर्थः नास्ति। घटः इति तत्र सप्तम्यन्तात् कर्मशब्दात् घट इत्यर्थे अटच् प्रत्ययः स्यात्। घटशब्दस्य कलशपर्यायः नास्ति। घटशब्दः कलशपर्यायः नास्ति। घटत इति घटः, अर्थात् घट धातुः अस्ति। घट धातुः अस्ति। घट धातोः तत्र किं भवति? नन्दिग्रहि पचादिभ्यो लुणिन्यचः इति पचादिगणपठितशब्देभ्यः अच् प्रत्ययः भवति। पचाद्यच्, पचाद्यच्, नन्दिग्रहि पचादिभ्यो लुणिन्यचः इति सूत्रम् प्रथमप्रकरणे अस्ति। तत्र पचादिगणपठित अच् भवति। तर्हि घट धातोः अच् प्रत्ययान्तः शब्दः घटः, न कलशः, न कलशः। तद् कलशभ्रमनिवारणाय मने घटः इति यदा मट्का इत्यर्थः भ्रमः भवितुमर्हति, तद् भ्रमनिवारणाय अत्र शब्दस्य व्युत्पत्ति अस्ति। घटत इति घटः, घटते इति घटः। तदनुसारं किं भवति? तत्र पश्यतु, कर्मणि घटते इति सप्तम्यन्तात्, सूत्रार्थः सप्तम्यन्तात् कर्मन् शब्दात् घट इत्यर्थे अटच् अटच् स्यात् इत्यर्थः। अटच् स्यात् इत्यर्थः। अटच् स्यात् इत्यर्थः। तर्हि किं भवति? तत्र कर्मन् इति शब्दः,
कर्मणि इति शब्दात् तत्र घट इत्यर्थे घटते इत्यर्थे तत्र किं भवति अठच् प्रत्ययः भवति तर्हि किं भवति कथं तत्र अठच् इति कर्मणि घटते इति कर्मणि व्याप्रियते इत्यर्थः कर्मणि व्याप्रियते इत्यर्थः कर्मणि व्याप्रियते इत्युक्ते सदा कर्मशीलः पुरुषः इत्यर्थे कर्मठः इति विशेषणं भवति सदा कर्मशीलः यः भवति सः कर्मठः भवति तर्हि तत्र कर्मन् इति शब्दात् अठच् प्रत्ययः चकारस्य संज्ञालोपः नकारस्यापि नस्तद्धिते इति लोपः तत्र टि लोपः भवति अन् इति कर्म इति भवति कर्म अठ कर्मठ इति शब्दः भवति कर्मठ कर्मणि घटते इति कर्मठः पुरुषः इति अग्रे अग्रिमं सूत्रं तदस्य संजातं तारकादिभ्य इतच् इति सूत्रं तदस्य संजातं तारकादिभ्यः इतच् इतच् प्रत्यय विधायकं सूत्रम् इतच् द्विशतोपरि प्रत्ययाः भवन्ति अस्मिन् प्रकरणे सामान्यतः 200 पर्यन्तं स्यात् इति मन्ये आहत्य न 200 न स्यात् 100 पर्यन्तं स्यात् प्रत्ययः तदस्य संजातं तारकादिभ्य इतच् इति अस्ति प्रथमान्तेभ्यः तारकादिभ्यः तारकादिगणः तारका पुष्प कर्णक मंजरी ऋजीषा क्षण सूत्र मूत्र निर्क्षमण पुरीशौ च बहवः शब्दाः सन्ति दीर्घाः गणाः तस्मिन् गणे ये शब्दाः भवन्ति तेभ्यः अर्थात् प्रथमान्तेभ्यः तारकादिभ्यः अस्य संजातम् इत्यर्थे इतच् प्रत्ययः स्यात् इत्यर्थः अस्य संजातम् इत्यर्थे इतच् प्रत्ययः स्यात् तर्हि तत्र किमस्ति अत्र संजातं तारकाः संजाताः अस्य इति तारकितं नभः तारकाः संजाताः इति तारकितं नभः इति अर्थात् तत्र आकाशे नक्षत्राणि तारकाः संजाताः नभः अत्र यथेष्टं नक्षत्राणि आगतानि सन्ति तादृशं नभः इत्यर्थे किं भवति तारकितं नभः इति प्रयोगः तारकितं नभः तर्हि तारकाः इति कथं व्युत्पत्तिः तत्र भवति तारकशब्दः तारकाः संजाताः इति तारका इति शब्दात् इतच् प्रत्ययः तारकितम् इति विशेषणं तारकितं नभः आकाशः तारका शब्दात् इतच् प्रत्ययः इतच् मध्ये चकारस्य संज्ञालोपः तर्हि तत्र कथं भवति तारका इत तारकित एस्यति च इति आकारलोपः तारकिक तारकित तारक इत तारकित पंडितः इति शब्दः श्रुतः खलु पंडितः शब्दः अपि एवमेवं जातम् पंडा संजाता अस्य इत्यर्थे पंडितः तर्हि पंडा इत्युक्ते बुद्धिः पंडा इत्युक्ते बुद्धि पंडितः नाम बुद्धिमान् इत्यर्थः न विद्वान् तर्हि कथं प्रयोगः पंडा संजाता अस्य इत्यर्थे पंडा संजाता अस्य इत्यर्थे
पण्डा शब्दात् इतच् प्रत्ययः भवति चेत् पण्डित इति शब्दः भवति। तद् गणे बहवः शब्दाः भवन्ति, बहवः शब्दाः एवमेवं भवन्ति। तत्र पुष्पित इति शब्दः, पुष्पित इति शब्दः भवति खलु। पुष्पित, पुष्पित, फलित, कुसुमित इत्यादि शब्दाः भवन्ति। तत्र बहवः शब्दाः भवन्ति। सूत्रितः, सूत्रितं, पाणिनिना एवं सूत्रितं, तत्र एवमस्ति। बहवः शब्दाः भवन्ति। तथा एकः कलङ्कितमिति शब्दः, कलङ्कः सञ्जातः अस्य, कलङ्कितः। गणं पश्यतु अनन्तरं, गणे बहवः शब्दाः भवन्ति। कज्जलं सञ्जातम् अस्य, कज्जलितः, कज्जलितः, कल्लोलितः, कञ्चुकितः, शृङ्गारितः, अङ्कुरितः, अङ्कुरितः इति शब्दः अस्ति। इति बहु प्रसिद्धप्रत्ययः, बहुभ्यः बहवः शब्दाः भवन्ति तेभ्यः। शाखितः, तरङ्गितः, कर्दमितः, मूर्छितः, मूर्छितः इति शब्दः अस्ति, मूर्छितः, अंगारितः, प्रतिबिंबितः, प्रतिबिंबितः, प्रतिबिंबः सञ्जातः अस्य इति प्रतिबिंबितः। एवं एवं दीक्षितः, दीक्षा सञ्जातः अस्य इति दीक्षितः। एवं एवं भवन्तः निर्माणं बहु शब्दाः 50 उपरि शब्दाः तत्र सन्ति। तेषां तेषां रूपाणि कृत्वा पश्यन्तु, बहवः परिचितशब्दाः तत्र प्राप्नुवन्ति। एतत् सूत्रं बहु प्रसिद्धमस्ति। तदस्य सञ्जातं तारकादिभ्यः इदच् इति सूत्रमस्ति खलु, एतत् बहु प्रसिद्धमस्ति। अस्तु, अग्रे गच्छामः। इट्ठाणं द्वयसच् दग्नच् मात्रच् तयप् ठक् ठञ् कञ् कुरपः इति वयं पठितवन्तः, स्मरति खलु, स्त्रीप्रत्ययप्रकरणे। तत्र द्वयसच् मात्रच् इति दग्नच् मात्रच् इति वदति, तत् सूत्रम् अत्र अस्ति। प्रमाणे द्वयसच् दग्नच् मात्रचः इति सूत्रम्। प्रमाणे द्वयसच् दग्नच् मात्रचः इति अग्रिमं सूत्रम्। प्रमाणे द्वयसच् दघ्नच् दध्नच् ऊरुदध्नम् इति रूपमस्ति। प्रमाणे द्वयसच् दध्नच् मात्रच्। तदस्य इति अनुवर्तते, पूर्वसूत्रात् तदस्य इति अनुवर्तते। तद्धिताः। प्रमाणार्थे भवति, प्रमाणार्थे विद्यमानात् प्रथमान्तात् द्वयसच् दध्नच् मात्रच् एते प्रत्ययाः स्युः। सूत्रार्थं पश्यतु। अस्य तदस्य अस्य प्रमेयस्य तत् प्रमाणम् इत्यर्थे, एतस्य प्रमेयस्य एतत् प्रमाणम् इत्यर्थे विद्यमानात् प्रथमान्तात् शब्दात् द्वयसच् दध्नच् मात्रच् एते प्रत्ययाः स्युः। प्रमाणमिति परिच्छेदकमात्रम् इत्यर्थः। तत्र एवमस्ति, प्रमाणं दर्शयति। यदा उदाहरणं तत्र पश्यतु, स्पष्टमस्ति। तत्र एवमस्ति, ऊरुद्वय कुत्र अस्ति, अत्रैव अस्ति, तदस्ति इति अनुवर्तते। ऊरु प्रमाणम् अस्य ऊरुद्वयसम्, ऊरुदध्नम्, ऊरुमात्रम् इति। तत्र किमस्ति, यदा ऊरुपर्यन्तम् इत्यर्थः प्रमाणं। यदा कुत्रचित् जलं कियदस्ति, एक लघु तटाकः अथवा नदीप्रदेशः,
तर्हि तत्र कियत् जलमस्ति इति पृच्छति चेत् तत्र ऊरुमात्रम् ऊरुद्वयम् ऊरुद्वयसम् इति ऊरुपर्यन्तम् ऊरुपर्यन्तम् ऊरु इति जङ्घा ऊरुपर्यन्तं जलमस्ति इति वयं वदामः। तत्र तावत्पर्यन्तं तस्य गहनता अस्ति तद् दर्शयितुम्, अर्थात् तस्य गहनता प्रमाणं दर्शयति, परिमाणं दर्शयति, परिच्छेदकमस्ति। तस्मिन् अर्थे ऊरुप्रमाणम् अस्य इति ऊरुद्वयसम्, ऊरुप्रमाणम् अस्य इत्यर्थे ऊरुदध्नम्, ऊरुमात्रम् अत्र ऊरुमात्रं तावत्पर्यन्तम् इत्यर्थे ऊरुमात्रम्, ऊरुप्रमाणम् अस्य। सर्वत्र विग्रहवाक्यं तु एकमेव अस्ति। न तत्र औन्नत्यं दर्शयति, औन्नत्यं दर्शयितुम् अयं प्रयोगः। तत्र प्रथमं द्वयम् ऊर्ध्वमानं दर्शयति, औन्नत्यं दर्शयति कियदस्ति। तदनन्तरं तद् महाभाष्ये अस्ति, तदेव महाभाष्यकारः तत्र प्रथमश्च द्वितीयश्च ऊर्ध्वमाने मतौ मम इति भाष्ये स्पष्टम् इति वदति। तत्र किमस्ति, प्रथमश्च द्वितीयश्च ऊर्ध्वमाने मतौ मम इति भाष्ये प्रमाणमिह परिच्छेदकमात्रं। प्रमाणशब्दस्य अत्र कः अर्थः? परिच्छेदः, परिच्छेदकः इत्यर्थः। तत्र मात्रच्च प्रस्थमात्रम् ऊरुमात्रम् इत्यादि कैयडः तावत्पर्यन्तम् इति। एतदेभ्यः इति सूत्रभाष्यस्वर अस्तु, तद् लघुशब्देन्दुशेखरे अस्ति, तावत् न गन्तुं शक्नुमः इदानीं। तर्हि कथं प्रक्रिया भवति? प्रथमान्तशब्दः ऊरु, ऊरुशब्दात् द्वयसच्, तर्हि ऊरुद्वयस चकारस्य लोपः भवति। ऊरुदध्न एवं मात्रच् भवति चेत् ऊरुमात्र। सर्वं नपुंसकलिङ्गे ऊरुदध्नम् ऊरुमात्रम् इत्यादि रूपाणि भवन्ति। तत्र प्रमाणार्थे आगतानां केषाञ्चन प्रत्ययानां लुक् लोपः अस्ति अग्रे। प्रसङ्गवशात् तद् लुक् लोपविषये अत्र प्रतिपादयति। प्रमाणविषयक प्रमाणार्थे आगतानां प्रत्ययानां लुक् लोपः भवति। तस्मिन् विषये तत्र वार्तिकद्वयं, द्वित्रिवार्तिकाः सन्ति। तत्र प्रथमं वार्तिकमस्ति प्रमाणे लः। ल इति प्राचीन आचार्याणाम् अनुसारम् अस्ति तत् ल इति प्रयोगः लुक् इत्यर्थः। लः इत्युक्ते तत्र लुक् लोप, लुक् इत्यर्थः। लुक् तद् पूर्वतन आचार्याणां मते तत्र एवमस्ति, ल इत्युक्ते लुक् इति। प्रमाणे लः, लुकः ला इति पूर्वाचार्य शास्त्र सिद्धा संज्ञा इति मनोरमा। मनोरमां पश्यन्तु, मनोरमायाम् अस्ति लुकः ल इति पूर्वाचार्य शास्त्र सिद्धा संज्ञा इति अस्ति। ल इत्युक्ते लुक् इत्यर्थः। तर्हि प्रमाणे वर्तमानाद् विहितस्य द्वयसजादेः लुक् वक्तव्य इत्यर्थः इति। प्रमाणे वर्तमानाद् विहितस्य द्वयसजादेः लुक् वक्तव्यः इत्यर्थः। प्रमाणार्थेषु ये प्रत्ययाः भवन्ति तेषां लुक् लोपः भवति इति। क्षमादि शब्दाः सन्ति तेभ्यः। क्षमादि ऊर्ध्वमान अतिरिक्त प्रमाणार्थक शब्दानां लुक् लोपः भवति इति। एते सर्वे वस्तुतः प्रमाणार्थकाः शब्दाः, प्रमाणार्थकाः, परिच्छेदक अर्थम्। तत्र शम इति शब्दः प्रथमं शमः, शमः इति शब्दः अस्ति, दिष्टिः इति शब्दः अस्ति, वितस्तिः इति शब्दः अस्ति। शब्दत्रयं शमः, दिष्टिः, वितस्तिः
तत्र क्षम इति शब्दः अस्ति। क्षमः इति शब्दः कथं भवति इति पश्यामः। क्षमः इत्युक्ते क्षमः इति शब्दस्य एक किं वदामः 14 अङ्गुलं 14 अङ्गुलम् इति परिमाणमस्ति क्षमः इति 14 अङ्गुलम् इति। क्षमः प्रमाणम् अस्य अथवा दिष्टिः प्रमाणम् अस्य। क्षमः दिष्टिः समानार्थः। वितस्तिः इति तदपि एक प्रमाणवाचकशब्दः। वितस्तिः प्रमाणम् अस्य इति एतेभ्यः शब्देभ्यः यः प्रमाणवाचकः अर्थः भवति तस्य किं भवति? तस्य लुक् लोपः भवति। द्वयस्य जातेः लुक् लोपः भवति। अर्थात् यत् प्रमाणवाचकशब्दः भवति तत्र तस्य लोपः भवति। तत्र क्षमः प्रमाणम् अस्य इति विग्रहः। क्षमः प्रमाणम् अस्य इति विग्रहे तस्मात् यः कोऽपि वा प्रत्ययः भवतु। यदा द्वयसच् इति स्वीकरोतु। द्वयसच् इति प्रत्ययः भवति चेत् तस्य द्वयसच् प्रत्ययस्य लुक् लोपः भवति। लुक् लोपः भवति। तेन किं भवति? क्षमः इति रूपं भवति, दिष्टिः इति रूपं भवति, वितस्तिः इति रूपम्। द्विगोः नित्यम् इत्यपि उक्तम्। अत्र द्विगुसमासः यत्र भवति प्रमाणवाचकैः सपरिमाणवाचकैः सह भवति तत्र तस्यापि किं भवति? नित्यं लुक् लोपः भवति इति उक्तं। नित्यं लुक् लोपः भवति। प्रमाणान्तात् द्विगोः परस्य द्वयसजातेः नित्यं लुक् स्यात्। पश्यतु, प्रमाणान्तात् द्विगोः द्विगुसमासः प्रमाणान्तवाची इति परिमाणवाचकशब्दः यस्य अन्ते भवति तत्रापि एवं भवति। तत्र नित्यं लुक् लोपः भवति। स्पष्टमस्ति भो, एतत् सर्वं विवरणं करणीयं नास्ति, भवन्तः जानन्ति। तत्र किमस्ति? द्विगुसमासः भवति इति विशेषतया तत्र उक्तं। द्विशमम् इति। द्विशमं पूर्वसूत्रेण तत् न प्राप्नोति। तत्र द्विशमशब्दात् मात्रच् प्रत्ययः भवति। मात्रच् प्रत्ययः भवति चेत् तस्य लुक् लोपः भवति। तावत् पर्याप्तं विवरणम् अहं पश्यामि। प्रमाणपरिमाणाभ्यां संख्यायाश्च अपि संशये मात्रच् वक्तव्यः। संशये मात्रच् वक्तव्यः। प्रमाणवाचिनः परिमाणवाचिनः संख्यावाचिनश्च संशये यत्र संशयः भवति तत्र मात्रच् वक्तव्यः इति। इत्युक्ते स्पष्टं नास्ति, कुत्रचित् संशयः अस्ति तावत्पर्यन्तम्। अर्थात् एतावदेव अस्ति इति अवधारणपूर्वकं नास्ति, अवधारणं न भवति। तत्र यत्र संशयः भवति तत्र मात्रच् प्रत्ययः वक्तव्यः इति वार्तिककारः। यथा शममात्रम् इति उदाहरणं दत्तं। शममात्रम् इत्युक्ते तत्र किं भवति? यत्र संशयार्थः भवति मात्रच्। अशममात्रम् इत्युक्ते कदाचित् एवं भवेत्, कदाचित् एवं भवेत् इत्यर्थे शममात्रम् इति। एतत् सर्वं परिमाणवाचकशब्दाः। शममात्रं, प्रस्थमात्रं, पञ्चमात्रम् इति सर्वे शब्दाः कीदृशाः भवन्ति? ते सर्वे शब्दाः शम, प्रस्थ, पञ्च एते सर्वे परिमाणवाचकशब्दाः। प्रथमशब्दः प्रमाणशब्दः शम, प्रस्थ इति परिमाणवाचकः शब्दः, संख्यावाचकशब्दः पञ्च।
एकैकस्य एकैकम् उदाहरणं दत्तं कदाचित् प्रस्तावपर्यन्तं कदाचित् पञ्च इति यत्र संशयः भवति तत्र तु मात्रस् प्रत्ययः भवति मात्रस् प्रत्ययः इति तृतीयं वार्तिकम् तर्हि तत्र शममात्रं कदाचित् इत्यर्थे भवति शमः स्यात् न वा कदाचित् भवति कदाचित् न भवति शमः स्यात् न वा स्याद्वादः प्रस्थः स्यात् न वा पञ्च स्यात् न वा इत्यर्थे तमात्रं पञ्चमात्रम् इति शब्दाः वत्वन्दात् स्वार्थे द्वयसच् मात्रचौ बहुलम् इति वतु यस्य अन्ते भवति वतु प्रत्ययान्तः शब्दः वतु प्रत्ययान्तः शब्दात् यदा तावत् यावत् इत्यादि शब्दाः वतु प्रत्ययान्तः तावत् तर्हि वतु प्रत्ययान्तात् स्वार्थे भिन्नार्थः नास्ति स एव अर्थः स्वार्थे द्वयसच् प्रत्ययः अपि भवति मात्रस् प्रत्ययः अपि बहुलं स्यात् विकल्पेन भवति बहुलं स्यात् विकल्पेन भवति वतु प्रत्ययान्त शब्देभ्यः स्वार्थे द्वयसच् मात्रच् प्रत्ययो स्तः इति वार्तिकस्य अर्थः यदा तावत् उतना हि एतदर्थे तावत् इति शब्दः तर्हि तस्मिन्नेव अर्थे तावदेव तावद्वयसं तावन्मात्रम् इति शब्दद्वयं तावदेव इत्यर्थे तावत् द्वयसच् तावद्वयसं तावत् मात्रच् तावन्मात्र तत्र तकारस्य नकारादेशः तावदेव अस्ति तत्र अग्रिमं सूत्रं पुरुषहस्तिभ्याम् अञ्च पुरुषहस्तिभ्याम् अञ्च पुरुषहस्तिभ्याम् अञ्च अञ्च इति चकारग्रहणेन चकार उक्तविषये चात् द्वयसच् आदयः त्रयः द्वयसच् दग्गणच् मात्रच् चकारग्रहणेन पूर्वसूत्राद् द्वयसच् दग्धनच् मात्रच् एतेषां त्रयाणाम् अनुवृत्तिः भवति द्वयसच् दग्धनच् मात्रच् अन्नपि भवति पुरुषहस्तिभ्याम् उक्तविषये इति शेषः पूर्वोक्तविषये प्रमाणविषये इत्यर्थः इति शेषः चाद्वयसच् एतत् सर्वं भवति तर्हि सूत्रार्थः एवं भवति प्रथमासमर्थ प्रमाणसमानाधिकरणवाची पुरुषः हस्तिम् इति प्रातिपदिकाभ्यां षष्ट्यर्थे अण्प्रत्ययः स्यात् तथा द्वयसच् दध्नच् मात्रच् प्रत्ययाः अपि स्युः तत्र वार्तिकस्य सूत्रस्य अर्थः तु मनोरमायामपि न दृश्यते इति कृत्वा अहं पूर्णम् उक्तवान् प्रथमासमर्थ प्रमाणसमानाधिकरणवाची पुरुष हस्तिम् इति प्रातिपदिकद्वयं प्रातिपदिकाभ्यां षष्ट्यर्थे अण् प्रत्ययः स्यात्
अण् प्रत्ययः स्यात् चकारग्रहणेन एते अन्ये प्रत्ययाः द्वयसच् दध्नच् मात्रच् एतेपि भवन्ति अस्तु किमस्ति तत्र उदाहरणं पुरुषः प्रमाणम् अस्य इति पौरुषम् पुरुषः प्रमाणम् अस्य पुरुषः प्रमाण पुरुष इति पुरुषः नास्ति सः ह्यूमन् बीइंग इति सः पुरुषः मैन इति पुरुषः नास्ति प्रमाणम् अस्ति एक परिमाणवाचक शब्दः सः पुरुषः इति अस्माकं पुरुषः नास्ति पुरुषः प्रमाणम् अस्य इति पौरुषम् इति पौरुषं धान्यम् इति भवति तर्हि पौरुषमिति तत्र पौरुषमिति अण्प्रत्यये पुरुषशब्दात् अण्प्रत्यये पौरुषमिति रूपं द्वयसच् भवति चेत् पुरुषद्वयसच् इति प्रयोगः भवति पुरुषद्वयसच् इति प्रयोगः पुरुषद्वयसम् इति प्रयोगः एवम् अन्यशब्दाः हस्तिशब्दादपि एवमेवं भवति हस्तिशब्दात् यदि अण्प्रत्ययः भवति चेत् हास्तिनं हस्तिं हस्तिम् इति शब्दः हस्तिन् इति शब्दात् अण्प्रत्ययः तत्र अण्प्रत्ययः भवति चेत् नकारस्य लोपः न भवति हस्तिन अहस्तिन अस्तिनम् कारण तत्र प्रकृतिभावः भवति खलु इनण्यनपत्ये इति सूत्रं स्मरतु इनण्यनपत्ये इति सूत्रेण तत्र प्रकृतिभावः भवति नकारस्य लोपः न भवति इनण्यनपत्ये इति प्रकृतिभावेन हस्तिनम् इति रूपं हास्तिनम् इति रूपं भवति तत्र हस्तिनम् इति हस्ति प्रमाणम् अस्य इति हस्ति प्रमाणम् अस्य गजपरिमितम् गजपरिमितम् इत्यर्थः स्यात् सोऽपि एक किं वदामः एवं परिमाणवाचकः शब्दः यत्तदेतेभ्यः परिमाणे वतुप् एतत् सूत्रं बहु प्रसिद्धं यत्तदेतेभ्यः परिमाणे वतुप् तत्र यत् एतत् इति शब्दद्वयं यत् परिमाणम् अस्य इति यत् परिमाणम् अस्य यावान् तावान् एतावान् इत्यादि प्रयोगाः भवन्ति खलु एतस्य प्रयोगः एवं भवति एतावत् इति तावत् इति भवति यावत् तावत् इत्यादि प्रयोगाः एवमेवं भवन्ति यावत् तावत् इत्यादि प्रयोगानां तत्र वतुप् इति प्रत्ययः विधीयते यत्तदेतेभ्यः परिमाणे वतुप् तदस्य इति अनुवर्तते तदस्य इति अनुवर्तते अस्य तत् परिमाणम् इत्यर्थे परिमाणवाचिनः प्रथमान्तेभ्यः किं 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 यत् तद् एतत् एभ्यः वतुप् स्यात् इत्यर्थः के शब्दाः सन्ति तद् अग्रिमसूत्रस्यापि अस्ति किञ्चित् प्रथमान्तेभ्यः किं यद् तद् एतत् एभ्यः एतत् सर्वं तत्र भवति इत्यर्थः तदस्य इत्यर्थे किम इत्यादीनाम् उदाहरणम् अग्रे वदति अत्र उदाहरणद्वयम् अस्ति किं किम् अस्ति इति पश्यामः यत् परिमाणम् अस्य इत्यर्थे यावान् इति शब्दः भवति पुल्लिङ्गे तत्र एवमस्ति पश्यतु यद् इति शब्दः यद् प्रमाणम् अस्य अर्थात एतावत् प्रमाणम् अस्य इतना उसका प्रमाण है जितना अथवा यत् परिमाणम् अस्य जितना इतना ये अर्थ में
यावत् इति शब्दः प्रयुज्यते न। यावदस्ति तावत् ददातु, जितना है उतना दो, ये एव जितना इति अर्थे यावत् इति शब्दः। तर्हि यत् इति शब्दात् वत् प्रत्ययः। तत्र आसर्वनाम्नः इति सूत्रेण तत्र यत् इत्यस्य तकारस्य स्थाने आ भवति, तर्हि यावत् इति भवति। यावत् दीर्घः भवति। यत् वतुप्, वतुप् मध्ये उप् इति भागस्य लोपः भवति। यत् वत् तकारस्य दकारस्य स्थाने आसर्वनाम्नः इति सूत्रेण आकारादेशः भवति। तर्हि या या आ दीर्घे यावत्, यावत् इति भवति। यावत् इति प्रातिपदिकम्, यावत् इति प्रातिपदिकम्। तस्मात् प्रथमा एकवचने पुल्लिङ्गे यावान् इति रूपं भवति। सुप्रत्यये पुनः सुप्रत्ययस्य यावान् सुप्रत्ययः भवति। यावान् सु, तदनन्तरं किं भवति तत्र यावत् सु, तत्र नुमागमः भवति। यावत् सु नुमागमः भवति। यावान् सु अत्वसन्तस्य इति सूत्रेण दीर्घः भवति। हलन्तपुल्लिङ्गप्रकरणं पश्यतु, तत्र एतत् सर्वमस्ति। अत्वसन्तस्य च अधातोः इति दीर्घः भवति। तर्हि यावान् इति भवति। पुनः तकारस्य लोपः भवति, सुप्रत्ययस्य लोपः भवति। तर्हि सुप्रत्ययस्य लोपः भवति हल्ङ्याभ्यो दीर्घात्। संयोगान्तस्य लोपः इति सूत्रेण तकारस्य लोपः भवति। तर्हि यावान् इति रूपं भवति। यावान् किं किं भवति? यावत् सु नुमागमः, यावन् सु दीर्घः, यावान् सु सुप्रत्ययस्य लोपः, यावान् संयोगान्तस्य लोपः इति तकारस्य लोपः, यावान् इति यावान् इति भवति। स्त्रीलिङ्गे तु यावती भवति, नपुंसकलिङ्गे तु यावत् इति भवति। त्रिषु लिङ्गेषु एतस्य यावान्, यावती, यावत्। एवमेव तावत् शब्दात् तावान्, एतावत् शब्दात् एतावान् इति रूपं। तदेव स्मित् सेम्। तावत् इति शब्दः भवति तावान् इति, तावत्। तत्, तत् इति शब्दात् तावत् इति भवति। तत् इति शब्दात् तावत् इति भवति। एतावत् इति शब्दात् वतुप् प्रत्यये एतावत् इति रूपं भवति। तद् शब्दात् वतुप् प्रत्यये तावत्, एतावत् शब्दात् वतुप् एतत् शब्दात् वतुप् प्रत्यये एतावत्। पुल्लिङ्गे तावान्, अनन्तरम् अत्र पुल्लिङ्गे एतावान्। अग्रिमं सूत्रम् किमिदं भ्याम्बोघः इति। किमिदं भ्याम्बोघः भवन्तः जानन्ति खलु? कियान्, कियान् इति प्रयोगः भवति। कियान्, कियान् अस्ति भो इति वदति, यान् अस्ति भो इति उत्तरं वदति। कियान् अस्ति भो, यान् अस्ति भो। कियती इति प्रयोगः स्त्रीलिङ्गे। कियती, कियती लज्जा एवं भवति। इयती इति प्रयोगः। इयती भावार्थ, भावानामपि दर्शनार्थम् एते प्रत्ययाः, एते शब्दाः भवन्ति। कियती अस्ति भो, कियती, कियती त्वरा, कियती त्वरा, भवत्याः बहु त्वरा अस्ति, कियती त्वरा इति वयं वदामः। इयती त्वरा तु अपेक्षिता अस्ति भो इति उत्तरं। तत्र एवम् एते सर्वे शब्दाः वस्तुतः बहु नित्यपरिचिताः शब्दाः। अस्माकं भाषायां वयं सर्वदा एतेषां शब्दानां प्रयोगं कुर्मः। तेन एतेषां व्युत्पत्तिः अपि ज्ञातव्यं। कियान् इति। तर्हि किम् इदम् इति शब्दद्वयं। किम् इदं, किमिदं भ्याम्, किं शब्दात् इदं शब्दात् किं भवति? वतुप् स्यात्, वकारस्य स्थाने खकारः आदेशः भवति। आभ्यां वतुप् स्यात्, खस्य वस्य च खः, व इत्यस्य स्थाने ख प्रत्ययः भवति। आभ्यां वतुप् स्यात्,
आभ्यां प्रथमान्ताभ्याम् अस्य तत्परिमाणम् इत्यर्थे वतुप् स्यात्। वकारस्य खकारः इत्यर्थः। वकारस्य स्थाने खकारादेशः भवति। किं शब्दाद् पश्यतु, कियत् अनन्तरं कति एतयोः मध्ये महान् भेदः अस्ति। कियत् इति यत्र भावं दर्शयति तत्रैव कियत् इति शब्दः भवति। यदि रियली संख्या दर्शयति चेत् कति इति प्रयोगः भवति। कति किलो भवति, कियत् किलो इति प्रयोगः न भवति। कति किलो, कति किलो भवति, परन्तु कति लज्जा इति प्रयोगः न भवति। कियती लज्जा इति प्रयोगः भवति, परन्तु कियत् किलो इति प्रयोगः न भवति। अर्थात् एतयोः द्वयोः मध्ये महान् भेदः अस्ति। कति इति केवलं तदेव अग्रिमं सूत्रं, किमः संख्यापरिमाणे डति च इति सूत्रमस्ति, तद् नियमः अस्ति। तथा कति अनन्तरं कियत्, एतयोः भेदः अवगन्तव्यः। प्रयोगे भेदः अस्ति। यत् परिमाण संख्याविषयकं सूचनं भवति तत्र यस्य संख्यारूपेण परिमाणं भवति तत्र कति। यत्र तथा नास्ति यथा लज्जा, पञ्चलज्जा इति प्रयोगः न भवति, तत्र संख्या न भवति। यदा कियती लज्जा अस्ति इति, पञ्चलज्जा अस्ति वा षड् लज्जा अस्ति वा इति प्रयोगः न भवति, कारणं तत्र संख्यया तस्य परिमाणं न भवति। एतावती लज्जा इत्यादिकं भवति, एतावती त्वरा इत्यादि प्रयोगः भवति। एतावत् दूरं, यावत् दूरं, कियत् दूरम् इति प्रयोगः। अस्तु, प्रक्रियां पश्यामः। कियान्, किं परिमाणम् अस्य, किं परिमाणम् अस्य इति विग्रहवाक्यं। किं शब्दात् वतुप् प्रत्ययः, किं शब्दात् वतुप् प्रत्ययः, किं वा वतु वत्, वकारस्य स्थाने खकारादेशः, खकारादेशः, खकारस्य स्थाने आयनेयीनीय इति सूत्रेण इय। कथं भवति, किं ख त, प्रथमं तु किं वत्, किं वत्, ततः वकारस्य स्थाने खकारादेशः। तर्हि किं ख त, ख इत्यस्य स्थाने पुनः इय आदेशः, आयनेयी इय आदेशः। तर्हि किं भवति, किम् इयत् इति भवति। किम् इयत्, इदं किमोरीष्टि इति एकं सूत्रमस्ति, हलन्तपुल्लिङ्गप्रकरणे अस्ति। इदं किमोरीष्टि इति सूत्रेण तत्र किं भवति, किम् इत्यस्य स्थाने की इति आदेशः भवति। की इति आदेशः भवति। इदं किमोरीष्टि मनोरमायाम् अस्ति। इदं किमोरीष्टि इति तत्र किं भवति, की इति भवति। की इयत्, यस्य इति च इति इकारलोपः, तर्हि को इयत् कियत् इति रूपं, कियत् इति रूपं भवति। कियत् इति जाते सति तस्य प्रथम एकवचने सुप्रत्यये पूर्वोक्तप्रकारेण तत्र नुमागमः इत्यादिकं भवति, तत्सर्वं भवति, विभक्तिकार्यं भवति। कियान् इति कियान्, कियान् श्रमः, कियान् श्रमः इति तस्य वाक्यप्रयोगः, कियान् श्रमः इति। एवमेवम् अग्रिमः शब्दः अस्ति इयान्। इयान्, इदं परिमाणम् इत्यर्थे, इदं परिमाणम् अस्य इत्यर्थे
यान् इति शब्दः इदं परिमाणम् अस्य इत्यर्थे इदं शब्दात् वत् प्रत्ययः इदं वत् स्थाने घकारादेशः इदं खत् इदं घकारस्य स्थाने इय आदेशः इदं इय अनन्तरम् इदम् इति शब्दस्य स्थाने इ आदेशः इ इयत् यस्यति च इति इकारलोपः तर्हि इयत् एतदेव केवलं प्रत्ययमात्ररूपम् अस्ति एतत् इयान् इति एतस्य रूपस्य वैशिष्ट्यं नाम अत्र प्रकृतिः नास्ति अत्र अस्मिन् रूपे प्रकृतिः लुप्ता अस्ति प्रत्ययमात्ररूपम् अस्ति एतत् पश्यतु इदम् इति अस्ति खलु इदम् इयत् इदम् इयत् इदं शब्दस्य स्थाने कः आदेशः भवति इ इति आदेशः भवति तर्हि इ इति प्रकृति इयत् इति प्रत्ययः यस्य इति च इति सूत्रेण कस्य लोपः भवति ईकारस्य लोपः भवति ईकारः प्रकृति ईकारस्य लोपः भवति ईकारस्य लोपः भवति प्रकृति पूर्णं लुप्ता इदानीं केवलं प्रत्ययमात्ररूपमपि भवति तर्हि इयान् इति केवलं प्रत्ययः एव अस्ति तत्र प्रकृतिगता तर्हि यान् यान् इति रूपं भवति यान् यान् श्रमः तस्यापि पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे भवति कियान् कियति कियत् कियान् कियति कियत् इति भवति इयान् इयति इयत् इति स्त्रीलिङ्गे त्रिषु लिङ्गेषु भवति किमिदम्भ्यां मोघः इति किमः संख्यापरिमाणे डति च किमः संख्यापरिमाणे डति च चकारात् वतुप् प्रत्ययः अपि भवति चकारग्रहणेन वतुप् प्रत्ययः अपि भवति किमः संख्यायाः परिमाणं परिच्छेदः किमः संख्यापरिमाणे संख्यायाः परिमाणं परिच्छेदः किं शब्दः प्रश्ने वर्तते का का अस्य संख्या इत्येवं संख्यापरिच्छेदविषयकप्रश्ने विद्यमानात् किं शब्दात् प्रथमान्तात् अस्य इत्यर्थे डति प्रत्ययश्च स्यात् इत्यर्थः पश्यतु सूत्रार्थं का अस्य संख्या इति संख्या उत्तररूपेण अपेक्षिता अस्ति संख्यावाचक शब्दः 1 2 3 संख्या उत्तररूपेण संख्यापरिच्छेद विषयक प्रश्ने विद्यमानात् किं शब्दात् प्रथमान्तात् अस्य इत्यर्थे डति प्रत्ययः भवति डति डति प्रत्यये तु किं भवति ड इत्संज्ञा अस्ति ड इत्संज्ञा अस्ति चेत् किं भवति तत्र कति इति शब्दः भवति कति किं प्लस् डति किं प्लस् डति डकारः इति भवति अति टिलोपः टेः तर्हि किं भवति क अति कति किम् इत्यस्य टिलोपः भवति चेत् क अति कति तत्र किं भवति कति इति नित्यबहुवचनान्तशब्दः जस् प्रत्ययः भवति कतिः कति कतयः इति सिद्धरूपं नास्ति एवं न कुर्वन्तु कतिः कति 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 कतयः इति केवलं नित्यबहुवचनान्तं कति कति कतिभिः कतिभ्यः कतीनां कतिषु इत्येव सिद्धरूपम् अस्ति कति कति कतिभिः कतिभ्यां कतीनां कतिषु इति सिद्धरूपं भवति
तर्हि कति जस् जस् भवति चेत् तत्र लोपः भवति, तस्य जस् प्रत्ययस्य लोपः भवति। जस् प्रत्ययस्य तत्र किं भवति, बहुगणवतुडति संख्या इति संख्यासंज्ञा अस्ति, डति च इति तत्र षड्भ्यो लुक् इति अस्ति, षट्संज्ञा भवति, तस्य षट्संज्ञा भवति, षट्संज्ञा भवति चेत् षड्भ्यो लुक् इति लुक् लोपः भवति। एतत् सर्वं हलन्तपुल्लिङ्गप्रकरणविषयः, भवन्तः तद् द्रष्टुं शक्नुवन्ति। तदिदानीम् अहं न वदामि, भवन्तः द्रष्टुं शक्नुवन्ति। षड्भ्यो लुक् इति सूत्रं पश्यन्तु। अस्तु, इति एकं रूपम् अभवत्। वतुप्पु प्रत्ययः भवति चेत् कियन्तः इति रूपं भवति। वतुप्पु प्रत्ययः भवति चेत् कियन्तः, कियनिव भवति। तत् वतुप्पु प्रत्ययः भवति चेत् कियन्तः बहुवचनं, कियन्तः इति प्रयोगः। तर्हि कति इत्यपि प्रयोगः संख्याविषये प्रश्नवाचकम् अस्ति। कियन्तः अपि, कियन्तः जनाः आगताः, कियन्तः जनाः आगताः, वयं वक्तुं शक्नुमः 10 जनाः आगताः। वर्गे कियन्तः छात्राः सन्ति, 10 छात्राः सन्ति इति अस्ति। एवं तत्रापि संख्या शक्यते, संख्या शक्यते। तत्र कियन्तः इत्यत्रापि संख्या उत्तररूपेण संख्या भवति। परन्तु कियत् इति पूर्वमुक्तं वतुप्पु प्रत्ययान्त कियत् इति शब्दस्य तथा न भवति। एते सर्वे शब्दाः भाषायाः प्राथमिकशब्दाः, एतेषाम् अवगमनम् अत्यन्तम् अनिवार्यम् आवश्यकं च। तत्र कारणम् एतद् बहु प्राथमिकविषयः एषः। अस्तु, इदानीं वयम् अत्र तिष्ठामः।